दशकं 64 गोविन्दाभिषेकः मोक्षाब्धिरहम् आलोक्य शैलोद्धरणादिरूपं प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वाम् अभिमत्य विश्वे नन्दं भवज्जातकमन्वपृच्छन् आलोक्य शैलोद्धरणादिरूपं प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वाम् अभिमत्य विश्वे नन्दं भवेज्जातकमन्वपृच्छन् गर्गोदितो निर्गदितो निजाय वर्गायता तेन तव प्रभावः पूर्वाधिकस्त्वय्यनुरागयेषाम् ऐतिष्ठतावत् बहुमानभारः गर्गोदितो निर्गदितो निजाय वर्गायता तेन तव प्रभावः पूर्वाधिकस्त्वय्यनुरागयेषाम् ऐतिष्ठतावत् बहुमानभारः तातोऽवमानोदिततत्त्वबोधः सुरादिराजः सह दिव्यगव्या उपेत्य तुष्टावसनष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौलिनाथे ततोऽवमानोदिततत्त्वबोधः सुरादिराजः सह दिव्यगव्या उपेत्य तुष्टावसनष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौलिनाथे स्नेहस्नुतैस्त्वां सुरभिः पयोभिः गोविन्दनामाङ्कितमभ्यसिञ्चत् ऐरावतोपाहृत दिव्यगङ्गा पादोभिरिन्द्रोऽपि च जातहर्षः स्नेहस्नुतैस्त्वां सुरभिः पयोभिः गोविन्दनामाङ्कितमभ्यसिञ्चत् ऐरावतोपाहृत दिव्यगङ्गा पादोभिरिन्द्रोऽपि च जातहर्षः जगत्त्रयीशे त्वयि गोकुलेशे तथाभिषिक्ते सति गोपवाटः नाकेऽपि वैकुण्ठपदेभ्य लभ्यां श्रियं प्रपेदे भवतः प्रभावात् जगत्त्रयेशे त्वयि गोकुलेशे तदाभिषिक्ते सति गोपवाटः नाकेऽपि वैकुण्ठपदेभ्य लभ्यां श्रियं प्रपेदे भवतः प्रभावात् कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तु मानेतुमगाः पुरीं त्वं तां वारुणीं कारणमर्त्यरूपः कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतुमगाः पुरीं त्वं तां वारुणीं कारणमर्त्यरूपः ससम्भ्रमं तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्यतातम् उपागतस्तत्क्षणमात्मगेहं पिता वदत्तच्चरितं निजेभ्यो ससम्भ्रमं तेन जलाधिपेन
प्रपूजितस्त्वं प्रतिगृह्यतातम् उपागतस्तत्क्षणमात्मगेहं पिता वदत्तच्चरितं निजेभ्यो हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तत् दुरापमन्यैस्त्वम् अधीदृशस्तान् हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तत् दुरापमन्यैस्त्वम् अधीदृशस्तान् स्फुरत्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरं निमग्नाः खलु गोपसङ्गाः त्वयैव भूमन् पुनरुद्धृतास्ते स्फुरत्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरं निमग्नाः खलु गोपसङ्गाः त्वयैव भूमन् पुनरुद्धृतास्ते. श्लोकम् ऐसबलमुरारे और कुट्टी सान्द्रारकम्. करबदरवदेवं देवकुत्रावतारे निजपदमनवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि माम् आमयेभ्यः करबदरवदेवं देवकुत्रावतारे निजपदमनवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि मामयेभ्यः. श्रीहरये नमः.